नमस्ते मित्राणि। अस्मिन् वर्षे संस्कृतसप्ताहः आगस्ट् मासस्य 6 दिनाङ्कादारभ्य 12 दिनाङ्कपर्यन्तं वर्तते। तस्मिन् समये विद्यालयेषु प्रतियोगिताः भविष्यन्ति एव। तस्मिन् सन्दर्भे संस्कृतसंवर्धनप्रतिष्ठानस्य क्रीडनकानि पुस्तकानि च पारितोषिकरूपेण ददातु इति निवेदयामि। तत्र 30% अपकर्षः अपि वर्तते। अस्य लाभं स्वीकुर्वन्तु इति निवेदयामि। अपि च संस्कृतशिक्षकाणां कृते NEP 2020 अपि च शिक्षकाणां तत्र भूमिका इत्यस्मिन् विषये शोधपत्रस्य आह्वानमपि कृतं वर्तते। तत्र प्रथम द्वितीय तृतीय पत्राणां कृते सम्माननमपि वर्तते। भवन्तः कृपया तत्र भागं वहन्तु इति निवेदयामि। जयतु संस्कृतं, जयतु भारतम्। नमस्कारः।